श्री स्वामी समर्थ सिद्धकुञ्जिका स्तोत्र। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रमुत्तमं, येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नार्गला स्तोत्रं कीलकं न रहस्यकं, न सूक्तं नापि ध्यानं च न नास्यो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवानाम् अपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वशं स्तम्भोच्चाटनादिकं, पाठमात्रेण संसिद्धेत् कुञ्जिका स्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लूं हूं क्लीं जूं सः। ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ज्वल हं सं लं क्षं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिणी नमस्ते मधुमर्दिनी, नमः कैटभारिणी नमस्ते महिषार्दिनी, नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै हिंकारी प्रतिपालिका, क्लींकारी कामरूपिणी बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐंकारी वरदायिनी, विजय चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। दां दीं धूं दुर्जटे पत्नी वां वीं वुं वागधीश्वरी, क्रां क्रीं क्रूं कालिका देवी, शां शीं शूं मे शुभं कुरु। हूं हूं हुंकारूपिणी जं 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 जम्बनादिनी, भ्रां भ्रीं भ्रूं भैरवी भद्रे भवानी ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हां क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा, कां कीं खूं खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागर्तिहेतवे, अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत्, न तस्य जायते सिद्धिरण्ये रोदनं तथा। इति श्री रुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। श्री स्वामी समर्थ।